येनाक्षरमावनायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरचितम्। वयं कुत्र कियत्पर्यन्तम् आगतवन्तः? एतत् सर्वम् अभवत् खलु? उक्ते च इति पर्यन्तम् इति सूत्रपर्यन्तं वयं दृष्टवन्तः। उक्ते च इति सूत्रपर्यन्तं ह्यः आश्वयुज्या बुञ्य इति अग्रिमं सूत्रम्। आश्वयुज्या बुञ्य इति अग्रिमं सूत्रम्। आश्वयुज्या इति अस्ति। तत्र उक्त इत्यर्थे उप्यन्ते इति उक्ते इति पूर्वसूत्रात् अनुवर्तते। उक्ते इति कालात् इत्यपि अनुवर्तते। उक्ते इति अनुवर्तते, कालात् इति अनुवर्तते। तत्र शेषे तद्धिताः ज्ञाप्रातिपदिकात् अनन्तरं प्रत्ययः परश्च सर्वम् अनुवर्तते। तत्र कालाठन्य इत्यस्य अपवादः अस्ति एषः इति ठन्यः अपवादः इति तत्र उक्तमस्ति। सप्तम्यन्तात् आश्वयुजी शब्दात् उक्ते अर्थे वुञ्य स्यात् इत्यर्थः। तदेव कालाठन्य इति विहितस्य इत्यर्थः। कः शब्दः? आश्वयुजी शब्दात् इत्यर्थः। तत्र पश्यतु, अत्र अस्ति सूत्रार्थः दत्तः अस्ति। सप्तम्यन्तात् आश्वयुजी शब्दात् उक्ते अर्थे उप्यन्ते उक्ते अर्थे वुञ्य स्यात् इत्यर्थः। वुञ्य स्यात् इत्यर्थः। तत्र आश्वयुजकाः माषाः इति अस्ति। तत्र आश्वयुजी इत्युक्ते वस्तुतः कः अर्थः? आश्वयुग्भ्यां युक्ता पौर्णमसी इति किमस्ति? आश्वयुजी इति शब्दस्य अर्थः। आश्वयुजी इत्युक्ते किमस्ति? अश्वयुग्भ्याम् इति युक्तः इत्यर्थः। आश्वयुजी इति अश्विननक्षत्रेण सह युक्तः कालः। नक्षत्रेण सह युक्तः पौर्णमसी इति आश्वयुजी इति अस्ति। आश्वयुजी अश्वयुग्भ्याम्, अश्वयुग् इति नक्षत्रद्वन्द्वो, तेन कारणेन अश्वयुज् इति अश्वयुग्भ्यां युक्ता पौर्णमसी आश्वयुजी, आश्विन पौर्णमसी इति अस्ति। आश्वयुग्भ्यां युक्ता पौर्णमसी आश्वयुजी। तत्र आश्वयुज्याम् उक्ता वपनं कृतवन्तः माषाः इत्यर्थे कः शब्दः? आश्वयुजकाः इति शब्दः। आश्वयुजकाः माषाः। आश्वयुजकाः माषाः आश्वयुज्याम् उक्ताः इत्यर्थे आश्वयुजकाः इति शब्दः। आश्वयुज्याम् आश्वयुजी इति आश्वयुग्भ्यां युक्ता पौर्णमसी इति अर्थः। तद् मनोरमायाम् अस्ति। अश्वयुग्भ्यां युक्ता पौर्णमसी इति आश्वयुजी। तत्र तस्मिन् काले उक्ता, तस्मिन् काले वपनं
यज्जातं तस्य आश्वयुजी इति शब्दः आश्वयुजी इति शब्दात् वुञ् प्रत्ययः भवति आश्वयुजकाः माषाः एक वेरैटी अस्ति माषः इत्युक्ते उडुद् माषस्य एक वेरैटी अस्ति तद् तस्मिन् काले तस्य वपनं भवति आश्विन पौर्णमसी काले तस्य वपनं भवति तर्हि तद् आश्वयुजकाः माषाः इति तद् उच्यन्ते तत्र तस्मिन् काले भवति इति कृत्वा तर्हि तत्र एवं तस्य प्रक्रिया भवति प्रक्रियां वयम् एकवारं पश्यामः आश्वयुजी इति शब्दः आश्वयुजी इति शब्दात् किं भवति वुञ् प्रत्ययः आश्वयुजी इति शब्दात् वुञ् प्रत्ययः वुञ् प्रत्यये तत्र किं भवति वुञ् प्रत्ययस्य ञकार भवति वु इत्यस्य स्थाने युवोरनाकौ इति अक आदेशः भवति अक आदेशः भवति चेत् आश्वयुजी अक इति भवति आश्वयुजी अक इति भवति चेत् तत्र पुनः यस्यति च इति इकारलोपः आश्वयुज अक आश्वयुजक इति रूपं भवति विशेषणमस्ति कस्य माषा माषाः इति विशेषणं युजकाः इति प्रयोगः भवति ग्रीष्म सूत्रं पश्यामः एकनिमेषः ग्रीष्म वसन्ताद् अन्यतरस्याम् इति सूत्रं ग्रीष्म वसन्ताद् अन्यतरस्याम् इति पुनरपि स एव विषयः उक्तविषयः वपनं धान्यवपनमेव विषयः वुञ् प्रत्ययः भवति वुञ् प्रत्ययस्य अनुवृत्तिः भवति ग्रीष्म वसन्तात् अन्यतरस्याम् इति द्विपदं सूत्रं ग्रीष्म वसन्तात् अन्यतरस्याम् इति द्विपदं सूत्रं तत्र ग्रीष्म शब्दः अस्ति वसन्त शब्दः अस्ति तस्तेभ्यः ताभ्यां शब्दाभ्यां विकल्पेन अन्यतरस्यां विकल्पेन वुञ् प्रत्ययः स्यात् उक्ते अर्थे तत्र ग्रीष्माद् बालमनोरमायाम् अर्थः तु दत्तः अस्ति पश्यतु ग्रीष्मात् वसन्तात् च सप्तम्यन्तात् उक्ते अर्थे वुञ् वा स्यात् इत्यर्थः विकल्पेन वुञ् प्रत्ययः भवति कौन सा के शब्दाः ग्रीष्म इति शब्दः वसन्त इति शब्दः ग्रीष्मात् वसन्तात् सप्तम्यन्तात् उक्ते अर्थे वुञ् प्रत्ययः विकल्पेन स्यात् इत्यर्थः यदा उदाहरणाय तत्र कः शब्दः दत्तः अस्ति उदाहरणाय ग्रैष्मकः शब्दः ग्रैष्मम् इति शब्दद्वयं तद् वैकल्पिकं यदा वुञ् प्रत्ययः भवति चेत् ग्रैष्मकम् इति रूपं भवति यदि वैकल्पिकम् अस्ति वुञ् प्रत्ययः यदि नास्ति तर्हि ऋतु अर्थक अण् प्रत्ययः भवति तर्हि वुञ् प्रत्यये ग्रैष्मकम् इति रूपम् अण् प्रत्यये सति ग्रैष्मम् इति रूपं भवति कथमस्ति तस्य अर्थः कः भवति ग्रीष्मे उक्तं ग्रैष्मकं ग्रीष्मकाले वपनं कृतं यस्य कस्यापि तद् वस्तुतः तद् क्रॉप् किं भवति ग्रैष्मकम् इति वदति यदा एतादृशप्रयोगाः वस्तुतः भवन्तः जानन्तु संस्कृतभाषायाः व्यावहारिकत्वं कथम् आसीत् इति
यदि लोके एतस्याः भाषायाः प्रयोगः भाषितभाषारूपेण न आसीत् तर्हि एतादृशानां शब्दानां का आवश्यकता अस्ति? एते शब्दाः नाटकेषु न उपयुज्यन्ते। ग्रैष्मकं वा ग्रैष्मं वा नाटकेषु वा काव्यस्य कृते नास्ति। एते शब्दाः सामान्यतः व्यावहारिकदृष्ट्या एतद् वस्तुतः कृषिक्षेत्रेषु व्यवहारे भवति। ग्रैष्मकं भवति, वासन्तकं भवति, एतत् सर्वं व्यावहारिकशब्दाः, अत्यन्तव्यावहारिकाः शब्दाः। यदा वयं समासप्रकरणं पठितवन्तः तत्रापि अहं दर्शितवान् एवं बहवः व्यावहारिकशब्दाः भवन्ति। तेन स्पष्टमस्ति एतद् अत्यन्तजनसामान्यपर्यन्तम् एतस्याः भाषायाः दैनन्दिनव्यवहारे आसीत् इति। अन्यथा एतादृशशब्दाः न व्युत्पाद्यन्ते, तस्य आवश्यकता नास्ति। तर्हि ग्रैष्मकम् इति शब्दः ग्रीष्मशब्दात् ग्रीष्मे उक्तम्। एकनिमेषः क्षम्यताम्, अग्रे गच्छामः। तर्हि ग्रीष्मे उक्तम् इत्यर्थे ग्रैष्मं ग्रैष्मकम् इति शब्दद्वयम्। ग्रीष्म शब्दात् वुञ् प्रत्ययः, ग्रीष्म शब्दात् वुञ् प्रत्ययः, वुञ् प्रत्यये सति ग्रीष्म वु युबुरनाकौ इति अक आदेशः। ग्रीष्म अक आदिवृद्धि ग्रै भवति, ग्रैष्म अक यस्य दिच इति अकारलोपः, ग्रैष्म अक ग्रैष्मक ग्रैष्मकम् इति रूपं भवति। सुप्रत्ययमादेशे पूर्वरूपे ग्रैष्मकम् इति रूपं भवति। तदनन्तरं पुनः अग्रिममस्ति अण् प्रत्ययान्ते तु ग्रैष्मम् इति रूपं भवति। तत् पूर्वं वयं कृतवन्तः बहुवारम्। अण् इति भवति चेत् आदिवृत्ति इत्यादिकं भूत्वा ग्रैष्मम् इति रूपं भवति। वासन्तकं वासन्तम् इति रूपद्वयम्। वासन्तकम् इत्युक्ते कः अर्थः? वसन्ते उक्तम् इत्यर्थे वासन्तकम् इति शब्दः। वसन्ते विग्रहवाक्यं किं भवति? वसन्ते उक्तम् इत्यर्थे वासन्तकम् इति शब्दः। भुञ् प्रत्ययः, अक आदेशः, आदिवृद्धि, वासन्तक इति शब्दः। तस्यामादेशे पूर्वरूपे वासन्तकम्। वासन्तम् इति अण् प्रत्ययान्तः शब्दः। अण् प्रत्ययान्तः शब्दः वासन्तम् इति भवति। तावदेव अस्ति। देयं ऋणे इति अग्रिमं सूत्रम्। देयं ऋणे कालात् इति अत्रापि अनुवर्तते। कालात् इति अनुवर्तते अत्र। तत्र जातः इति सूत्रात् तत्र इति अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वे अधिकाराः अत्रापि भवन्ति। तत्र किमस्ति? देयं ऋणम् इत्यर्थे देयं ऋणं यदा किं वदामः तद् देयं ऋणम् इत्युक्ते किं वदति? EMI इत्यादिकम् अस्ति खलु। यदा प्रतिमासं पूरणीयं भवति, प्रतिमासं देयम् इति कृत्वा भवन्तः हौस् लोन् स्वीकरोति, तर्हि तस्य प्रतिमासं तत् पूरणीयं भवति। तर्हि मासे देयं ऋणं मासिकं, मासे देयं ऋणं मासिकं, प्रतिमासं पूरणीयम् इति तादृशं ऋणं। वर्षे पूरणीयं चेत् वार्षिकं भवति। तर्हि मासिकम् इति शब्दः अत्र। मासिकम् इति शब्दः बहुषु मासे भवः मासिकम् इति वयम् इतः पूर्वं पठितवन्तः। अत्र देयं ऋणम् इत्यर्थे मासे देयं ऋणम् इत्यर्थे तत्र किं भवति? ऋणे सति इत्यर्थः। पश्यतु, तत्र कालादित्येव तत्र इति अनुवर्तते। मुञ् इति निवृत्तं, मुञ् नास्ति अत्र। सप्तम्यन्तात् कालवाचिनः देयम् इत्यर्थे यथाविहितं प्रत्ययः स्युः इति सूत्रार्थः। सूत्रार्थः स्पष्टः। किं सूत्रार्थः भवति अत्र? सप्तम्यन्तात् कालवाचिनः
कस्मिन् अर्थे देयम् इत्यर्थे तत्र प्रत्ययानाम् अर्थः भवति देयम् देयम् इत्यर्थे यथाविहितं प्रत्ययाः स्युः परन्तु तत्र नियमः अस्ति तस्मिन् देयद्रव्ये ऋणे सति इत्यर्थः यदा ऋणमस्ति चेदेव अन्यत्र नास्ति ऋणमस्ति चेत् एवं भवति अर्थात् किमपि ऋणं स्वीकृतं तस्य प्रतिपूर्तिः करणीया प्रतिमासं प्रतिपूर्तिः करणीया अस्ति तर्हि प्रतिपूर्तिकरणार्थं मासे अस्ति अथवा सप्ताहे अस्ति तद् आधारेण कालवाचकशब्दात् देयं ऋणम् इत्यर्थे कः प्रत्ययाः भवन्ति तत्र भिन्नभिन्नप्रत्ययाः भवन्ति अत्र कालात् ठञ् इति ठञ् प्रत्ययः भवति चेत् तत्र किं पश्यतु अत्र मासिकम् इति शब्दः मासिकं मासे कालवाचकशब्दः इति कृत्वा ठञ् प्रत्ययः भवति मासे देयं ऋणम् इत्यर्थे मासिकम् इति शब्दः मासिकं मासशब्दः मासे देयं ऋणम् इत्यर्थे मासशब्दात् ठञ् प्रत्ययः भवति ञकारस्य संज्ञालोपः ठ इत्यस्य ठस्यैकः इति इकादेशः ठस्यैकः इति इकादेशः मास मास इक यसेति च इति अकारलोपे मास इक मासिक मासिक इति शब्दः भवति मासिक सुप्रत्ययमादेशे पूर्वरूपे मासिकम् इति रूपं भवति मासिकम् तावदेव तत्र वक्तव्यमस्ति अग्रिमं सूत्रमस्ति कलाप्यश्वत्थयवबुसाद् वुन् इति सूत्रम् कलाप्यश्वत्थयवबुसाद् वुन् इति सूत्रम् कलापिन् अश्वत्थ यवबुस इति शब्दत्रयम् किं किमस्ति कलापिन् अश्वत्थ यवबुस् अत्र परस्पर संबंधः नास्ति अनन्तरं प्रत्ययाः अपि इदानीं देयं ऋणं तावत् समाप्तम् इदानीं तत्र भिन्न तत्र एकं विषयः उक्तः इदानीम् अपरविषयः अत्रापि अस्ति देयं ऋणमेव अस्ति देयं ऋणम् इत्यर्थे एव अस्ति परन्तु शब्दाः भिन्नाः देयं ऋणं देयं ऋणम् इति अनुवर्तते अत्रापि कालात् इति अनुवर्तते कालवाचिभ्यः इति भवति कालवाचिनः तत्र इति अनुवर्तते शेषे शैक्षिकप्रकरणं शेषे एतत् सर्वम् अत्रापि भवति तत्र कलापिन् अश्वत्थ यदा कलापिनः भवन्ति इति कलापिन् इत्युक्ते मयूराः कलापिनः भवन्ति मयूरः कलापिनः भवन्ति इति तस्य आशयः नाम किमस्ति मयूराः यदा तेषां पंखान् विस्तार्य यदा ते मयूराः नृत्यं कुर्वन्ति इत्यादिकं वदति मयूराः नृत्यं किमपि न कुर्वन्ति किं मयूराः नृत्यं पठितवन्तः वा किमपि नास्ति तदा अस्माकम् आरोपः मयूराः नृत्यं कुर्वन्ति इत्यादिकम् आरोपितभावः मयूराणां नृत्यम् इति किमपि नास्ति तद् किमपि चेष्टाः करोति तदेव वस्तुतः अत्र किमस्ति यस्मिन् काले मयूराः कलापिनः भवन्ति सः उपचारात् कलापी इत्युच्यते अर्थात् यस्मिन् काले मयूराः कलापिनः भवन्ति तस्य कालस्य उपचारात् सः कालः कलापी इत्युच्यते यदा वृष्टिकालः भवति वृष्टि यदा समीपम् आगच्छति यदा आकाशे मेघाः भवन्ति तस्मिन् काले मयूराः तेषां पंक्तीनां पंखानां विस्तारं कुर्वन्ति ते पूर्ण पंखानां विस्तारं कुर्वन्ति तर्हि सः कालः किमुच्यते उपचारात् लक्षणया उपचारात् इत्युक्ते लक्षणया कलापी इत्युच्यते स कालः लक्षणया कलापी इत्युच्यते तर्हि स कालवाचकशब्दः अस्ति कलापी इति
अर्थात यस्मिन् काले मयूराः कलापिनः भवन्ति सः कालः उपचारात् कलापी इत्युच्यते। सः कालः कलापी उच्यते। तर्हि तस्मिन् काले देयं ऋणम्, तस्मिन् काले देयं ऋणम् इत्यर्थे किं भवति? तद् वस्तुतः किञ्चित् किं वदामः, पुरातनकालस्य सम्प्रदायः स्यात्, अनन्तरं कश्चन कालः निश्चितः स्यात्, अस्मिन् काले एवं कलापिनः भवन्ति मयूराः इति ग्रामीणव्यवहार एतत् सर्वमस्ति। वस्तुतः नागरिकव्यवहारे एतादृशं सामान्यतः न भवति, एतत् सर्वं ग्रामीणव्यवहारिकशब्दाः। तर्हि तत्र कलापिनः किं भवति? कलापिनः यथा यदा यदा एवं भवति तस्मिन् काले देयं ऋणम्, मयूराः कलापिनः भवन्ति तस्मिन् काले देयं ऋणम् इत्यर्थे कलापकम् इति शब्दः, कलापकम् इति शब्दः। पश्यतु कीदृश ऋणं भवति इति। यदि एकस्मिन् वर्षे मयूराः कलापिनः न भवन्ति तर्हि तस्मिन् वर्षे ऋणं न प्रत्यर्पणीयम्, तदपि भवति। यदि कलापिनः न भवन्ति एकस्मिन् वर्षे तर्हि ऋणं न देयम् इति अस्ति, इति स्यात्। अस्तु, तत्र देयं ऋणं कलापकम् इति। कलापशब्दः मूलशब्दः कः भवति? किं भवति? तत्र मूलशब्दः भवति कलापिन् इति शब्दः। कलापिन् इति मूलशब्दः। कलापिन् इति शब्दात् वुन् प्रत्ययः। सूत्रार्थं पश्यतु। कलापिन् अश्वत्थ यवबुस। यवबुस इति पदद्वयं नास्ति, तद् यवबुस इति एकं पदमस्ति, तद् वदामि अहं। यवबुस वदामि अग्रे। कलापिन् अश्वत्थ यवबुस एभ्यः कालवाचिभ्यः सप्तम्यन्तेभ्यः देयं ऋणम् इत्यर्थे वुन् स्यात् इत्यर्थः। तत्र वुन् स्यात् किमस्ति? कलापिन् अश्वत्थ यवबुस एभ्यः कालवाचिभ्यः सप्तम्यन्तेभ्यः देयं ऋणम् इत्यर्थे वुन् प्रत्ययः स्यात्। तर्हि कलापिन् इति शब्दः, कलापिन् शब्दात् वुन् प्रत्ययः। वु इत्यस्य अक आदेशः। कलापिन् अक, कलापिन् अक, कलापिन् अक नस्तद्धिते इति सूत्रेण तत्र टि लोपः। नस्तद्धिते इति सूत्रेण टि लोपः। टि लोपः भवति चेत् कलापिन् इति शब्दः, कलापिन् इत्यस्य टि इन् इति अस्ति, अन्तिम इन्। कलापिन् इत्यस्य अन्तिम इन् इत्यस्य लोपः भवति। तर्हि कलाप इक, कलापिक, कलापिक, कलापिकम् इन् अस्ति खलु, कला सत्यं न इन् लोपः भवति, कलापकम् इति भवति। कलाप अक, कलापक, कलापकम् इति भू इति अकादेशः, कलापकम् इति रूपं भवति। अस्तु, अश्वत्थस्य फलम् अश्वत्थः, तद्युक्तः कालः अपि अश्वत्थः। अश्वत्थवृक्षः भवति, पिप्पल् इति। अश्वत्थवृक्षस्य यदा यदा फलानि भवन्ति तस्य कालः अस्ति। अश्वत्थवृक्षस्य यदा फलम् अस्ति अश्वत्थः इति, अश्वत्थस्य फलम् अश्वत्थः। तत्र फलागमः, अश्वत्थवृक्षे यदा फलागमः भवति तस्मिन् काले देयं ऋणम् इत्यर्थे। पश्यतु, तत्र यस्मिन् काले अश्वत्थाः फलन्ति तत्र देयं ऋणम् अश्वत्थकम् इति। यस्मिन् काले अश्वत्थाः फलन्ति, अश्वत्थवृक्षेषु फलागमः भवति, तस्मिन् काले देयं ऋणं किमस्ति? अश्वत्थकम् इति। पुरातनकाले एतत् सर्वं समये फलन्ति स्म, इदानीन्तनकाले समये न फलन्ति।
यदा इच्छति तदा फलन्ति इति अस्ति। कालस्य वेदर् कण्डीषन्स् चेञ्ज् अस्ति। पुरातनकाले तथा नासीत्। तेन कारणेन सर्वं निश्चितमस्ति, अर्थात् समयः निश्चितः अस्ति। यस्मिन् काले अश्वत्थाः फलं पश्यतु, एतत् सर्वम् अहं सर्वदा आश्चर्यम् अनुभवामि। एतत् सर्वम् आचार्येण पाणिनिना कथम् अन्विष्य आनीतवान् इति। कुत्र कुत्र ग्रामेषु कीदृशाः प्रयोगाः भवन्ति इति कथम् एतत् सर्वम् अन्विष्य आनयनं नाम यत् कठिनं कार्यमेतत्। पश्यतु, अत्र प्रयोगः अश्वत्थकम् इति प्रयोगः। अश्वत्थकम् इति अर्थात् तस्य अर्थः कः? यस्मिन् काले अश्वत्थाः फलन्ति तत्र देयं ऋणम्, तस्मिन् काले पूरणीयं धनं ऋणम्। अश्वत्थकम् इति अश्वत्थशब्दः, अश्वत्थशब्दात् बुन् बु इति अवशिष्यते। अक आदेशः अश्वत्थ अक यस्येति च इति अकारलोपः अश्वत्थक सुप्रत्ययमादेशे अश्वत्थकम् इति। यवम्, यवम् इत्युक्ते भवन्तः जानन्ति ज्वारि। यवम् इत्यस्य किं भवति? यवभुसं जौ तस्य भूसा, तस्य यद् आवरणं भवति खलु, भूसा इत्युच्यते। यवस्य तत् संस्कृतभाषायां भूसा इति वदति। भूसा इत्युक्ते यव धान्यानां पुरतः बहिः यद् आवरणं भवति तद् भूसा इत्युच्यते। तर्हि यवभूसा अर्थात् यस्मिन् काले यवभूसम् उत्पद्यते तत्र देयं ऋणं यवभूसकम् इति। यस्मिन् काले ज्वारि यदा वयं स्थापयामः तस्मिन् समये यदा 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 तस्य अत्र उत्पद्यते इति दृश्यते। मम उत्पद्यते इत्यर्थेन सह मम मनः नास्ति। यदा यस्मिन् काले भुवे यवे भूसं भवति तदपेक्षया यस्मिन् काले तत्र भूस निष्कासनं भवति। यदा यवम् आनीय वयं स्थापयामः, तदनन्तरं तद् क्रापिङ्ग् इत्यादिकं कर्तनं भवति, तद् आनयति, लुनाति इति वदति, तद् आनीय स्थापयति, तदनन्तरं तस्य भूसं निष्कासयति। सः कालः स्यात्, कश्चन कालः तादृशः। अत्र तु समुत्पद्यते इति अस्ति, अर्थात् यवं यदा स्थापयति तदा तत्र भूसम् आयाति तस्मिन् काले इति। सोऽपि भवितुमर्हति, अहं न जानामि। यस्मिन् यवभूसम् उत्पद्यते तत्र देयं ऋणम् इति यवभूसकम् इति अस्ति। अर्थात् यवे भूसं यदा भवति तदा देयं ऋणम्, तद् यवभूसकम् इत्युच्यते। यवभूसकम्, यवभूसा इति शब्दः, यवभूसा इति शब्दः। यवभूसशब्दात् वुन्, यवभूसशब्दात् वुन् प्रत्ययः भवति। वुन् प्रत्ययः भवति चेत् तत्र अक आदेशः भूत्वा यवभूसा अक यस्येति च इति अकारलोपः यवभूस अक यवभूसक इति रूपं भवति। तद् भवन्तः जानन्ति। तर्हि इदानीं तस्य विशेषणं विवरणम् अधिकम् आवश्यकं नास्ति। अग्रिमं वुञ् प्रत्ययविधायकं सूत्रं ग्रीष्म अवरसमाद् वुञ्। किमस्ति? ग्रीष्म इति एवमस्ति। ग्रीष्मावसरसमात् वुञ् इति अस्ति। ग्रीष्म अवसर इति स्यात् पुस्तकेन। किमस्ति? ग्रीष्म अवसर आम्, नै ग्रीष्म अवरसमाद् वुञ् इति अस्ति। अवरसमाद् इति समाशब्दः वत्सरे अर्थे सत्यं। समाशब्दः वत्सरे अर्थे भवति। समाशब्दः वत्सरे नित्यस्त्रीलिङ्ग बहुवचनं। ग्रीष्म अवरसमा अनयोः समाहारद्वन्द्वः अस्ति ग्रीष्मावरसम इति। ग्रीष्मकालः अवरसम, अवरसम इत्युक्ते अवरसम इति तस्य आशयः कः अस्ति? पूर्ववर्षः इति स्यात्। अवरासु समासु देयम् इति। अवरासु पूर्ववर्षः नास्ति, आने वाला अग्रिम इति। अवर इत्यस्य अग्रिम इत्यर्थः। अवरसम इत्युक्ते अग्रिमवर्षे इत्यर्थः।
अवरसम अवरसम इत्युक्ते अग्रिमवर्षे। तर्हि ग्रीष्मशब्दः ग्रीष्मे देयं ऋणम् इत्यर्थे तत्र भुञ् प्रत्ययः ग्रैष्मकम्। पूर्वम् अपि आगतमस्ति ग्रीष्म, तस्मात् किमस्ति ग्रीष्म, तत्र किमस्ति ग्रीष्म शब्द, तत्र कः प्रत्ययः आसीत्? ग्रीष्म वसन्तात् भुञ् प्रत्ययः एव आसीत्। न, तत्र उक्तार्थे अस्ति, अत्र ऋणम् इत्यर्थे अस्ति। भेदः सः। रूपं तु समानमस्ति ग्रैष्मकमिति। पूर्वं तत्र उक्तमित्यर्थे आसीत्, अत्र ग्रैष्मकमिति देयं ऋणम् इत्यर्थे अस्ति। समानरूपमस्ति। तद् सर्वं साहचर्यात् सन्दर्भात् अस्माभिः अर्थः गृहीतव्यः। यदा अर्थग्रहणस्य भिन्न भिन्न उपायाः सन्ति। तद् कदाचित् एकः प्रश्नः भवति, अरे ग्रैष्मकमिति पञ्चप्रकारेण ग्रैष्मकं दृश्यते। ग्रीष्मे उक्तमिति ग्रैष्मकं भवति, ग्रीष्मे देयं ऋणम् इति ग्रैष्मकं भवति। वो हिंदी भाषायां लग इति शब्दः अस्ति। सद् बहु मम सर्वदा लग इति शब्दः मम कृते बहु आश्चर्यकर शब्दः। तद् कस्मिन् अर्थे प्रयोक्तुं शक्यते इति भगवान् एव जानाति। अहं पतितवान्, मेरे पैर में लग गया इत्यारभ्य द्वयोः प्रेम संबंध पर्यन्तं लगा इति, दोनों के बीच में लग गया इति पर्यन्तं तत्र लगा इति शब्दस्य कुत्र कुत्र अन्वयः भवति इति तद् सहस्रार्थः अस्ति लगा इति हिंदी भाषा शब्दः। तद्वत् तद्धितप्रकरणेपि बहवः शब्दाः तादृशाः सन्ति। तद् वस्तुतः सन्दर्भानुसारं प्रकरणानुसारम् अस्माभिः अर्थः ग्रहीतव्यः भवति इत्यर्थः। तत्र ग्रैष्मकमिति मासिकमिति एतत् सर्वं बहुषु अर्थेषु प्रयुज्यते। तद् सन्दर्भानुसारम् अस्माभिः अर्थबोधः करणीयः इत्यर्थः। अस्तु, तर्हि ग्रीष्मे देयं ऋणं ग्रैष्मकम्, अवरसमे देयं ऋणम् आवरसमकम् इति। तर्हि अवरसम इत्युक्ते अग्रिमवर्ष इत्यर्थः। तर्हि अग्रिमे वर्षे देयं ऋणम् आवरसमकम् इति शब्दद्वयं। प्रक्रिया तु वक्तव्यं नास्ति इति मन्ये। ग्रैष्मकं तु भवन्तः जानन्ति, इदानीमेव उन्नीकृतवन्तः। अवरसम इति शब्दः अवरसमा इति अस्ति। अव्ययशब्दः अवरसमा। एतत् पश्यतु एकवारम्। एतस्य समाशब्दः वत्सरे अव्ययं नास्ति, नित्यस्त्रीलिङ्ग बहुवचनशब्दः, नित्यस्त्रीलिङ्गशब्दः समा इति। ग्रीष्म अवरसमा अनयोः समाहारद्वन्द्वात् पञ्चमी इति। तत्र देय ऋणम् इत्यर्थे आभ्यां भुञ् इत्यर्थः। आभ्याम् इति एताभ्यां शब्दाभ्यां, किं ग्रीष्म इति अवरसम इति शब्दाभ्यां किं भवति? तत्र एतद्वयं भवति। अस्तु, अवरसमा इति शब्दः। अवरसमा इति शब्दे तत्र किं भवति? अवरसमा इति शब्दात् भुञ् प्रत्ययः अक आदेशः। अवरसमा अक आदिवृद्धि, आवरसमा अक यस्यति च इति आकारलोपः, आवरसम अक आवरसमक इति रूपं भवति तत्र। एवम् आवरसमकं सुप्रत्यय अमादेशे पूर्वरूपे आवरसमकम् इति रूपं भवति। अस्तु, अग्रे अस्ति अग्रिमं वस्तु। अग्रिमं किमस्ति तत्र? अग्रिमं सूत्रं संवत्सर अग्रहायणीभ्यां ठञ्च इति अग्रिमं सूत्रं। संवत्सर अग्रहायणीभ्यां ठञ् च इति। संवत्सराग्रहायणीभ्याम् इति तत्र एकं पदं, ठञ् इति अपरं पदं,